सर्वेभ्यः नमः। मुख्य अतिथि प्रचार महोदय, शिक्षका शिक्षिका च, अहम् सुरभि चौधरी। भवन्तः सम्प्रति देशभक्ति विषये स्वस्य विचारं प्रस्तोतुम् इच्छामि। भारत महान् देशः अस्ति, यत्र विविधा संस्कृतयः परम्परा च। मम देश विश्वे यशस्वी अस्ति। अद्य अस्मिन् पावन अवसरे वयं सर्वे एकत्रिता भवामः, यथा अस्माकं मातृभूमि प्रति स्वयं आदरं प्रेम च व्यक्तयामः। भारत भूमि न केवलं एवं देश अपितु स भूमि यत्र धर्म सत्यं न्याय इति गुणा प्राचीन कालात् संपोषिता भवन्ति। अस्माकं राष्ट्रे अस्य गौरवस्य कारणम् अस्माकं महापुरुषः अस्ति, येषां त्यागेन बलिदानेन च अस्माकं देश स्वतन्त्रता अभवत्। देशभक्ति केवलं शब्देषु न अपितु कर्मेषु अस्ति। यदि अस्माकं कर्तव्यम् अकुर्मः, यदि वयम् अस्माकं समाजे कदाचित् किञ्चित् उपहारं न कुर्मः, तर्हि अस्माकं देशभक्ति निष्फला भवेत्। भारत भूमे अस्माकं प्रति यः ऋणः अस्ति, स केवलं सत्कर्मणा एवं परिशोध्य अस्ति। युवान अस्माकं देशस्य शक्ति अस्ति, तेषु सन्निहितं साहसं दृढता च अस्माकं राष्ट्रस्य उन्नये प्रयुक्तम् अस्ति। अस्माकं संस्कृति एकता सहोदय च अस्माकं शक्ति भवन्ति। पुनः करिष्यामि। ओम श नामवतु श नौ भुनक्तु श वीर्यं करवावहे तेजस्विनी अवधीतमस्तु मा विद्विषावहे। ओम शांति शांति शांति। धन्यवाद। वंदे मातरम्। Now, I would like to invite on the podium to our head girl, Bhumika Singh, to say a few lines on Independence Day.